వరములనిచ్చే నీ కరములకు గలగలగా తొడిగేమం పూజ్య ఓం ఆపోవాయం సర్వం విశ్వభూతాన్యావ ప్రాణాభావ పజవాభో నవాభో మృతమావ సమ్రాణాభో విరాణావ స్రాణావ చందావిష్యాభో జ్యోతికృష్యాభో యోగుష్యాభ సత్యమావ సర్వదేవతాభో భూర్భుస్రాభో కలశోదయన పూజా ద్రవ్యాణి సంప్రోక్షాధం బ్రహ్మణాం బ్రహ్మణస్పదాన శ్రీమన్నోదిభిస్సేద సాధనం గౌరీ విమాయ సవిధాం దక్షేకపదే ద్విపదే సవచష్పదే అష్టాపదే నవపదే బభూషే సహస్రాక్షరా ప్రమేయోన్న గణేశ గౌర్యౌ సాంగౌ సాయుధౌ సవాహనౌ సవ్యౌ సవదే పత్నీ పుత్రసమేతయోః అస్మిన్ భోగీపదేః మహాగణపతి భావయామి హర్ద్రామ్యే గౌరీ భావయామి గణేశాంబికాభ్యనా స్థిరో భూతా వరదో భూతా సముఖో భూతా సుప్రసన్నో భూతా స్థిరాంకృతా ధ్యాయామి ధ్యానం వక్రతుण्ड महाकाय सूर्यकोटि समप्रभा निर्विघ्नं कुरु मे देव सर्वकार्ये सर्वदा सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवी नारायणे नमोस्तुते ध्यायामि ध्यानं समर्पयामि आवाहयामि आसार्थमक्षतां समर्पयामि पादावन्द्योः पाद्यं समर्पयामि हस्तयोः अर्घ्यं समर्पयामि मुखे हारं समर्पयामि पञ्चामृतेन स्थापयामि पञ्चामृतं वयोनीतं वयोदधिकृतं मधु शर्करागसमायुक्तं स्नानार्थं प्रतिगृह्यतां तथाभिषेकः नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते स्तुतम्बोधराय एकदन्ताय विघ्नविनाशिने शुभस्ताय श्री वरदमूर्तये नमो नमः नमो देव्यै महादेव्यै शिवायै सततं नमः नमः प्रकृत्यै भद्रायै नेता प्रणतास्पदां गणेशाम्बिकाभ्यं नमः स्नानानन्तरं शुद्धोदकस्नानं यज्ञोपस्त्रार्थं कार्पासवस्त्रयुक्तं समर्पयामि यज्ञोपवीतम् अरं यज्ञोपवीतार्थमक्षं समर्पयामि दिव्य श्री चंदनं समर्पयामि अलंकरणार्थम आभरणार्थम अक्षतां समर्पयामि ओम सुमुखाय नमः ओम एकदन्ताय नमः ओम कपिलाय नमः ओम गजकर्णकाय नमः ओम लंबोदराय नमः ओम विकटाय नमः ओम विघ्नराजाय नमः पूर्वे विघ्नराजाय नमः ओम गणाधिपाय नमः ओम धूमकेतवे नमः ओम गणाध्यक्षाय नमः ओम भानुचंद्राय नमः ओम अक्रतुण्डाय नमः शुभकर्णाय नमः हिरण्मयाय नमः स्कंद शर्करा खंड कर्जूरा दधिक्षीरकृता च आहारं भक्षभोज्यं नैवेद्यं प्रतिगृह्यतां प्रोक्षा शर्करोपार कदलीफलं निवेदयामि ओम प्राणाय स्वाहा प्राणाय स्वं यानाय स्वाहा उदानाय स्वाहा प्राणाय स्वाहा समर्पयामि मंगलनीराजनम् गणपति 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 श्री महागणपति सिद्धि गणपति श्री महागणपति सिद्धि गणपति भाविन्तुनु निम्ने बहुरूप गणपति भाविन्तुनु निम्ने बहुरूप गणपति गणगणेनि महिमनु गल गणपति गणगणेनि महिमनु गल गणपति गणुतिंतुनु गणपति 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 श्री महागणपति सिद्धि गणपति वक्रतुंड गणपति बाल गणपति चिंतामणि गणपति क्षिप्र गणपति वक्रतुंड गणपति बाल गणपति चिंतामणि गणपति क्षिप्र गणपति हरिद्रा गणपति अर्क गणपति हरिद्रा गणपति अर्क गणपति वल्लभ गणपति साक्षी गणपति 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 श्री महागणपति सिद्धि गणपति भाविन्तुनु निम्ने बहुरूप गणपति गणगणेनि महिमनु गल गणपति गणगणेनि महिमनु गल गणपति गणुतिंतुनु प्रणुतिंतुनु गणपति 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 श्री गणपति मंगलम गणनाथाय मंगलम हरसुनवे मंगलम विघ्नराजाय विघ्नांतरेस्तु मंगलम निरादानंतरं शुद्धांतर्पयामि गजानन भगवान के जगदम्बे माता के सुप्रसन्ना विद्महे विघ्ननाशाय धीमहि तन्नो प्रचोदयात् गणाम्बिकाग्नेः रुद्रपत्नी धीमहि गौरी प्रचोदयात् दिव्यरवणयोक्तं पुष्पान् समर्पयामि అందరూ కూడా నమస్కారం చేసుకోండి నమో గణపతయే నమో గణపతయే నమః ప్రమథపతయే నమస్తే స్తుతంబోధరాయ ఏకదంతాయ విఘ్న వినాశినే శివస్వాయ శ్రీవరదమూర్తయే నమో నమః క్షమాపణ నమస్కారం సమర్పయామి
समर्पयामि प्रदक्षिणा नमस्कारं भावयामि यस्य स्मृत्यार्थनामोच्चार पूजा क्रियाशो न्यूनं सम्पूर्णदाय सत्यो वन्दे नमोच्युतं मन्त्रहीनं क्रियाहीनं भक्तिहीनं गणाधिपाय पूजनमयाधिप परिपूर्णस्वानेनादृता गौरी घनाधिपति षोडशोपचारजय भगवान् सर्वात्मकादं जय गणेश गौरी दिव्यगणानन्द अर्पणमस्तोत्तरे भगर्मण्य विघ्नमस्तु भवन्तो बृन्दोत्तरे भगर्मण्य विघ्नमस्तु सहस्रपरमादेवी शतमोदा शताङ्कुरा सर्वगं हृतमे भावं दूर्वादुस्वप्न नाशने दूर्वादुस्वप्ननाशने सहस्र वाच्यता पुण्याहं पुण्याहं दीर्घमायरस्तो शिवावसन्तो सौमनस्यमस्तु पुण्याहं दीर्घमायरस्तो शिवावसन्तो सौमनस्यमस्तु पुण्याहं दीर्घमायरस्तो शिवावसन्तो सौमनस्यमस्तु अपौपस्पृश्य अक्षतं जारिष्टं जास्तु अर्चितप्रार्चित प्रियमेधासु अर्चितार्चन्दोत्रगा उदापरणं भृत्नर्चितार्चितप्रार्चित गन्धापांसो मंगल्यं जास्तु अक्षतापादवायुष्यमस्तु पुष्पाणि पादोषो श्रेष्ठमस्तु ताम्बूलादिपादो महदैश्वर्यमस्तु दक्षिणापादो भूतैं जास्तु सर्वाराधनेश्वर्चितमस्तु पुण्याहं वादयिष्ये वाचिदम् ओम भद्रं कर्णेक्षुण्याव देवाः भद्रमस्य भाक्षधीरत्राः स्थिरैरङ्गैस्तु शुभांस समभिः यशेव देवभिर्जदायुः द्रविणोदाद्रविणसस्तरस्य द्रविणोदास्तरसप्रियं सदो द्रविणोदा विरवते विष्णो द्रविणोदारासदे दीर्घमायुः सवितांश्चासभिधानस्वत सर्वदादिं सविधानो रासदां दीर्घमायुः नमो नमो भूतिजाय मानवन्धां केदर्शता मेचक्रे भागं देवेर्भरदान्द्रान्द्रास्त्रि दीर्घमायुः आपवन्तं जीवसे दीर्घायुत्वाय वचते अस्वाहुदा गिरिनामन्य मानोमर्त्यन्मर्त्योरोहविमेजातविदोषोऽस्माद्देहि प्रजाभिमस्तु आरोग्यमस्तु सत्सङ्कर्मास्तु कर्मसमृद्धस्तु भूतसमृद्धस्तु वेसमृद्धस्तु शास्त्रसमृद्धस्तु धनधान्यभरतं समृद्धस्तु ऐशान्यामहृदेशे सर्वारिष्ट अरिष्टनिरसमस्तु यत्पातं तत्प्रतिगतमस्तु यत्श्रे शुक्रांगारकबुधबृहस्पतिश्चराहो केतुसोम साहित्यवरोगा सर्वे ग्रहाः प्रियन्ता तिथिकर्ममुहूर्तविद्यवदा प्रियन्ता नैरुत्यादिशि शाम्यन्दो होरां शाम्यन्दो पारणं शाम्यन्वेदयः प्रथमकनिषेधादिवर्धन्तां शिवार्दवस्सन्दो प्रथमकनिषेधादिवर्धन्तां शिवार्दवस्सन्दो शिवा वर्षदिस्सन्दो शिवा नस्पतिस्सन्दो होरात्रे शिवेस्यादां उत्तरे भगर्मण्य विघ्नमस्तोत्तरोत्तर महामहाभिरुद्धस्तोत्तरोत्तर शुभाक्रियासमुद्यां अद्यप्रवाक्ष्येवाश्च प्रियन्ता माहेश्वरी वरुगा मात्र प्रियन्ता नरुगा वरुगा प्रियन्ता आर्या वेदायुज्ञानश्च प्रियन्ता ब्राह्मणाश्च प्रियन्ता ब्रह्माश्च महेश्वराश्च प्रियन्ता शुद्धा मेधे प्रियता प्रियता भगवान् नारायणः प्रियता भगवान् वर्जन्यः प्रियता भगवान् स्वामी महाजनः प्रियता भगवान् पितामहः कर्मणि शुद्धि वृद्धि अभ्युदय कर्मणि महागणानो नमः कुर्वाणाय आशीर्वचनम् अपेक्षमाणाय आयुष्मदे स्वस्ति भवन्तः ब्रुवन्तु आयुष्मदे स्वस्ति आयुष्मदे स्वस्ति आयुष्मदे स्वस्ति ओम प्रध्यामस्तो ओम प्रध्यामस्तो सदया भवाजमान होमन्त्रं सर्वधेहोपयादं यशोणमक्कुम अशुभोष्वन्तरा भूतान्तो श्नोकामुप्राः सर्वावृद्धि बुद्धिं भवन्तो भ्रवन्तो बुद्धिं भवन्तो भ्रवन्तो बुद्धिदावृत्तिसम्मतिः बुद्धिं भवन्तो भ्रवन्तो बुद्धिदावृत्तिसम्मतिः बुद्धिं भवन्तो भ्रवन्तो बुद्धिदावृत्तिसम्मतिः मुखसमावृत्या वर्षितुं सम्पूर्णस्तु इदमस्य गोत्रः गौतमस गोत्राभिवृद्धिस्तु निर्मल वंशाभिवृद्धिरस्तु नगेश्वर वंशाभिवृद्धिरस्तु शांति पुष्टिस्तु शिष्टास्तु शुभकं शुभमस्तु प्रथमे गोब्राह्मणेभ्यः शुभं भवतु भगवान् हस्तोष्पति प्रियताम् ओम श्रुति गो हव्यामरत श्रुति नागं श्रुतिं इदं यद्धरकं श्रुतिभ्यः ऋतेन सत्यं प्रसावा यज्जुतिन्ना श्रुते पावकाः अर्घश्रुति प्रदमश्रुति विप्रश्रुति कविः श्रुति रोजदाहुदः उदर्के श्रुते स्तमपुरा धरातन्देरते तव ज्योते कुश्यर्चयः हे वन्दिल वस्तमाम शुद्धं शुद्धे धर्मः शुद्धे रथेवा बुद्धां समो शुद्ध आशीर्वावान्मुक्तो इंद्र शुद्धो नारहि शुद्ध शुद्धा विरोधेभिः शुद्धो रञ्जिधानारि शुद्धो होद्य सोम्यः इंद्र शुद्धो विदानारि शुद्धो रत्नाधाशे शुद्धो रत्नाजिघ्नति पवित्रेण आत्मानमोदयस्ता येन सहस्रधारेण तावहान्यपुन्द्रा राजापुत्रं पवित्रमो शतोद्यां हिरण्मयो तेन ब्रह्मविदोभयो ओम ब्रह्महिमनेः इंद्रस्य नीति साहमापदातो सोमस्वस्यारस्वेच्या यमो राजा प्रभृताभिप्तमात्वा यादवेदा मोर्जयन्त्यापनातो प्राच्यान् देवार्त्योमान
प्राच्यां देवार्जुमार्जन्तां दक्षिणायां दिशमाधावरोमार्जन्तां अपोपस्पृश्यां प्रदेश्यां देशे गृहां पशवोमार्जन्तां उदयीर्षां निश्चां भवस्पतिवार्जन्तां ऊर्ध्वायां यज्ञसंवत्सरयुक्तार्जन्तां अपोधराधरे नागेभ्योमार्जन्तां एतेभ्यो ब्राह्मणेभ्यो नानागोत्रेभ्यो नानानाभ्यः చెప్పండి శ్రీ లక్ష్మీనారాయణ ఉమామహేశ్వర ఆదిత్యాది నవగ్రహ స్వరూపేభ్యః బ్రాహ్మణేభ్యः స్వస్తి పుణ్యాః వాచన మంత్ర జప దక్షిణ మానస ఉత్సాహ పరిమిత హిరణ్యం తుభ్యం అహం సంప్రదదే నమః ఫల సమృద్ధిరస్తు యథాస్థానం ప్రవేశయామి తదనంగా సాంకరణ సిద్ధ్యర్థం అంకురారోపణం కరిష్యే వావృణో శరభాయ ఋషిబంధవే విభత్సామక్షద్రవృద్ధవదృష్టం దృష్టుభౌదశోభితం త్రివీరం ఇంద్రస్తోమేద పంచరసేన సత్యమిదౌ భాతేన అక్షతం తీసుకోండి తేన సగరేణ రక్షా భాతేన సగరేణ రక్షా ఏనమధ్వోపదే రాధా దానవేంద్రో మహాపదః రక్షేమా జగవాసే సూర్యాదిమానాం గ్రహణావచందాన పూజిత ఫలసిద్ధిరస్తు దేవోభిరక్షతు ఏనమధ్వోపదే రాధా దానవేంద్రో మహాపదః దేత్వామభిపద్నామి రక్షేమా జలమాగదా పవిత్రేణ ఆత్మానూత దేశానేన సత్రధారేణ నామభావిత్వా రాజా అజతోజ్యం గ్రణమయోగేన బ్రహ్మ విదోయం భూతం బ్రహ్మ ప్రీమహే దక్షిణమహి స్వాహ యత్వాహ వృద్ధపరోపమన్యునాయవట్య సుకల్పమగ్నేతత్తౌపనస్పోతి వయాంసి తత్తే మన్యోప్రాప్తస్య పృథివీర్దసే ఆదిత్య విష్ణుర దేవావసోస్మాభరణో మేదినీ దేవీ సుందరా స్యాత్వసుదా దేవీ వాసవే ब्रह्मवर्षदृणां सर्वनिपुणः देवी हिरण्यगर्भिणी देवी प्रसोदरी सदने सत्यानी सीता समुद्रवती सावित्र्यानो देवी माक्षंगी महोधरणे महोद्यतिष्ठतु शृंगे शृंगे यज्ञे यज्ञे विभीषणी इंद्रपत्नी व्यापिनी सर्जः वायुमते जलधेनी स्वयंधाराजा सत्यञ्जोपरिविदे सुवर्तंगाय विष्णुपत्नी महे देवी माधवी माधवप्रियां लक्ष्मीं प्रियसखीं देवीं तमां धनुर्धनाय विद्महे सर्वसिद्धेदेवेभ्यः स्त्रीयुगं पुरा मन्दामि भ्रूणामहं शतं धामानि सप्तजा शतं वो शतं वो तथ्येवो निजनं मरणेवो सतिकृता गोभादित्पिता सदयत्स्नवदपोषं सहिर्नादाश्रयो नवदपोषं पोषति सम्मदन्ते सोमे साराज्ञाः यस्मै करोति ब्राह्मणः सङ्ग्राशृङ्गारयामि संवाधारयामि स्योतप्रदन्ताधारयामि भास्करेन्द्राधारयामि विक्रमजेन्द्राधारयामि मंगलाभोजेन्द्राधारयामि नित्यानान्द्राधारयामि लोकमानान्द्राधारयामि चित्रान्द्राधारयामि भद्रोजेन्द्राधारयामि मोरेन्द्रेन्द्राधारयामि गात्रदेन्द्राधारयामि संवाधारयामि स्योतप्रदन्ताधारयामि भास्करेन्द्राधारयामि विक्रमजेन्द्राधारयामि मंगलाभोजेन्द्राधारयामि नित्यानान्द्राधारयामि लोकमानान्द्राधारयामि चित्रान्द्राधारयामि भद्रोजेन्द्राधारयामि मोरेन्द्रेन्द्राधारयामि गात्रदेन्द्राधारयामि गोभोधिपदमस्त्यमात्मच्छूरिप्रकाशकः यावत् पूजां करिष्यामि तावत् सुखसिरो भव दीपदेव्यै नमः दीपस्वरूपस्यै महाकाली महालक्ष्मी महासरस्वती दीपशिखां स्पृष्ट्वा सुदर्शना विद्महे राधादेवी तन्नश्चकर प्रचोदयात् दीपदेव्यै नमः नमस्कारान् समर्पयामि शक्तिः वरददेवत्सुजादिव्ये प्रणश्या सुषेदृशे प्रभाज्ञानां तम्मा देवाभ्यदतु प्रोत्रा भूस्था ब्राह्मूर्या वेशन्तीं मया सौन्दमत्यो विपश्यति प्राणि देयीं शृणो चित्तं मन्दोमान्दौ पक्ष्यं दिश्वदिश्वदश्वध्यन्ते वदामि अहमेव स्वयं तमनाष्टं देवेभिर्तमानुषेभिः किं कामयेतं तमुग्रं गृणोमितं ब्रह्माणन्तं रक्षन्तं समेधा अहं रुद्राज धर्मरातनो विक्रम महद्विशेषवेदवावो अहं जदाय समदं गणं यावा पृथिव्यावेश अहं स्वेद्रस्य मूर्धन्वं योजनस्वा अन्तः समुद्रे ततोपतिष्ठे भुवान् श्वदानं ज्यामर्ष्णो स्मृजामि अहमेव मादेव प्रभां व्यार्थमाना भुवनाश्वा पर्वदिवावरेना प्रति तन्नो देवी प्रचोदयात् अस्मिन् कलशे गौरी मायसनिदानि दक्षते कवदे द्विपदे सा चतुष्पदे अष्टापदे नवपदे भूषे सहस्राक्षरापमेभ्यो मन्नो सक्तुमिव तदावदामदं द्वयत्रधि रामसावानकृता त्रासकाय सख्यानिजाते भद्रेशां लक्ष्मीर्हिताधिवादि प्रणो देवी सरस्वती वाजेभिर्वादने उपे वन्दे वाञ्छिल्लाभाय चन्द्रार्तकृतशेखरां पुषारूढां शोधां शैलपुत्रीं यशस्विनीं शैलपुत्री नमः शैलपुत्री मावाहयामि ओं गदानाः हस्ताभ्यां
अक्षमालाकमण्डलो देवी प्रसीदमयि ब्रह्मचारिण्यत्वमा ब्रह्म नमो देव्यै महादेव्यै शिवायै सततं नमः नमः प्रकृत्यै भद्रायै नियताः प्रणदास्तां नर्यप्रजां मे गोपाय अमृत्वा दिवसे दानान्यस्मानांच मुदे सत्ये प्रतिष्ठितास्मो ओम असुनी देवस्मा चक्षुपुणः प्राणनिधो देवं ज्योतिष्यं सूर्यमुच्छलं दा मनवदेवयाः सुस्ति नमोमयि प्राणः मत्वा प्राणानेवधा स्थाणवत्वये स्थिरो भवता वरदो भवता सुमुखो भवता सुखी भवति सुप्रसन्नो भवति ध्यायामि ध्यानम् अनेनां सर्वाङ्गभुजाकृतां नीलाश्मद्युतिभास्य पादतजगां सेवे महाकालिकां यामस्कवत्सुदेहरौ कमलजो हन्तुं मधुण्डैटभम् अक्षस्रपरशृङ्गदे जुपदिशं भक्तं धनुष्कुण्डिकां दण्डं शक्तिमसिञ्चितरमजलं घण्टां सुराभाजनं शूलं पाशुदर्शने तदेवमस्ते प्रसन्नादुनां सेवे सैरि भवर्तिनी मिहमः लक्ष्मीं सर्वजस्थितां घण्टाशूलहलानि शङ्खं सदे चक्रं धनुस्सायकं हस्ताब्देर्दवदीं घ्रान्तविदसच्छिदां सुगल्यप्रभां गौरीदेशमुक्तपात्रिजगदामातां भूतां महा पूर्वामत्र सरस्वतीं मनभजे शुम्भादिदैत्यार्थिनीं ध्यायामि नवरत्नखचित हेमस्वर्णसिंहासनार्थम् अक्षतां समर्पयामि पादारविन्दयोः पाद्यम् धारणा अहिरणा चक्षुदे योगश्वतवर्षस्य भजयति यनः सुदीर्घमादरः तस्मारिणाभोजशिक्षाधिनः आपोचनीयधातनः पञ्चामृतेन स्तवयामि पञ्चामृतमयोनिदं वजोदधिकृतं मधु शर्करासमाक्तं स्नानार्थं प्रतिगृह्यताम् अथाभिषेकः ओम तस्मादुपसुष्ठुतैतो सर्वसिद्धदेवे सरोजहस्ते धवळतमांशुकगन्धवादिशोभे भगवति हरिवदधेमदौज्ञे त्रिभुवनभूतिकरिप्रसीदवक्ष्यं मयि मेधा मयि प्रजा मयि यज्ञस्तेजो दधातु मयि मेधा मयि प्रजा मयि इन्द्रियं दधातु मयि मेधा मयि प्रजा मयि सूर्योऽभ्याजो दधातु हंसा विद्महे परमहंसाय धीमहि तन्नो हंसः प्रचोदयात् चले दुर्गा भराम्बिकाय नमः स्नानानन्तरं शुद्धोदकस्नानं शुद्ध आत्मनीयं समर्पयामि अक्षतां वस्त्रं प्रत्यक्षवस्त्रं समर्पयामि कंचुकं समर्पयामि यज्ञोपवीतार्थम् अक्षतां समर्पयामि उपवीतार्थं तर्यार्थम् अक्षतां समर्पयामि नवाराध्यायनकले भृगं सेव्येयहं पुनः अम्बिकाय नमः अनेक सौभाग्यदात्रीमानं कविग्रहाणि क्षत्रेन्द्रयुक्ताय नमः भृतिरोहास्मिन्वाद्यमनरहिताय नमः अनेकविधभासरवल्लभाय नमः ईश्वरसन्निध्याय नमः इति बाधाविनाशिनीन्द्रार्थिं देव्यै नमः ईश्वरार्थिं नमः लक्ष्मान्तरूपाय नमः लक्ष्मीर्मेधावरोधाय नमः पदविरुक्ताय नमः प्रथमाविदाप्रत्याय ऊर्ध्वपदाय नमः हरिवृत्याय नमः सर्वेश्वर्यं सर्वभ्याय नमः गुरुमूर्तिस्वरूपिण्यै नमः समस्तप्राणिदेयाय नमः सर्वसौन्दर्यै नमः कामाक्षिं कामहर्त्रीं कामेशाकरवासिन्यै नमः हारार्देहाय नमः कलहारभूषिताय नमः हरिलोचनाय नमः हरिललिताय नमः नागिनीदेव्याय नमः आत्मनिर्याय नमः ह्रीङ्कारार्णवसंस्तुभाय नमः समस्तलोकजन्ये नमः सर्वभूतेश्वर्यै नमः करीन्द्रारूढसंसेव्याय नमः कमलेश सहोदर्ये नमः लक्ष्मकाभूषाम्भाय नमः ह्रीङ्कारविन्दलक्ष्मिकाय नमः एकाक्षरी नमः एकरूपाय नमः ऐश्वर्यवदनाय नमः ओंकारवर्णव्याय नमः औदार्यप्रदाय नमः गायत्र्यै नमः गिरिजाकन्याय नमः गूढार्थबोधिन्यै नमः चन्द्रशेखरार्थाङ्ग्यै नमः चूडामणिभूताय नमः शान्तिचक्रवृन्दाय हेतुकी कुसुमार्चिताय नमः धर्मध्याय नारायण संहृत्यै नमः धीरक्षिण्यै नमः सुधर्मसंसेव्यै नमः धनराजाभ्युज्याय नारायण्यै नमः वर्जाय नमः अपराजाय नमः वैरहवं परमानन्दरूपाय नमः पाशाङ्कुशभयावर विलसत्करवल्लभाय नमः पुराणसूर्यदेव्यै नमः पुष्पमालाविराजिताय नमः पनीन्द्ररत्नशोभाढ्याय नमः वज्रेण नमः संज्ञै नमः मल्लाहिनं विक्रमा संहृष्टाय नमः ओम निम्बोष्ठ्यै भक्तसेव्याय नमः कन्याय भक्तकन्याय नमः भाग्यवती प्रदायिन्यै नमः भूतिदात्रे नमः हिरण्यसमृताय नमः श्रीमहेश्वर्यै नमः सर्वेष्ठाय नमः श्रीमहादेव्यै नमः विद्याप्रदायिन्यै नमः भावरूपाय नमः विश्वमोहिन्यै नमः शाङ्कर्यै नमः शत्रुसंहर्त्यै नमः त्रिपुराय नमः त्रिपुरेश्वर्यै नमः श्रीशारदा संसेव्याय नमः श्रीमत्सिंहासनेश्वर्यै नमः श्रीमन्वीरेन्द्र संसेव्याय समर्पयामि धूपदीपानन्तरं शुद्ध आत्मनीयं समर्पयामि नैवेद्यं निवेदयामि नैवेद्यं
हिरण्यवदक्षिणार्थम् अक्षतां समर्पयामि। मंगलमः नीराजनम् गौरी श्री गौरी श्री गौरी शिवुनि शिरमंदु ये गंगा चंदुलु वेसिना श्री गौरी शिवुनि शिरमंदु ये गंगा चंदुलु वेसिना श्री गौरी सतिगा तनमेनु चालिंची पार्वतीगा मरु जन्म धरिंची सतिगा तनमेनु चालिंची पार्वतीगा मरु जन्म धरिंची हम परमेशुनि कై तपिंची श्री गौरी शिवुनि शिरमंदु ये गंगा चिंदुलु वेसिना श्री गौरी नदी हैमवती नगकन्यगा तानु जनिंचिना जगदंबयै नदी हैमवती सुरलोकमुन तानु प्रभविंచిన సురలో నది మందాకిని నగకన్యగా తాను జనించిన నది మందాకిని ఒదిగి ఒదిగి పతి పదములందు నివసించియుండు గౌరీ ఎగిరి ఎగిరి పతి శిఖరు దూకి నడియుచుచుండు గంగా ఒదిగి ఒదిగి పతి పదములందు నివసించియుండు గౌరీ ఎగిరి ఎగిరి పతి శిఖరు దూకి నడియుచుచుండు గంగా లలిత రాగ కలితాంతరంగ గౌరీ లలిత జీవన తరంగ గంగా ధవలాబ్ద కీర్తి గౌరీ నవవేదమూర్తి గంగా కల్పాంతమైన భువనాంతమైన జతి ఎరుగని మృదు ఎరుగని బిగవిధి శ్రీ గౌరీ శివుని శిరమందు ఏ గంగా చిందులు వేసిన శ్రీ గౌరీ మనోయం సేజాదవేదోగా नमस्कार చేసుకోండి ओम महादेव्यै विद्महे सर्वशक्त्यै धीमहि तन्नो देवी प्रचोदयात् गास्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गे प्रचोदयात् दिव्य स्वर्ण अक्षर नमस्कार చేసుకోండి दिव्य स्वर्ण वेदोक्त मंत्र पुष्पाक्षतानि समर्पयामि अथ प्रदक्षिणं అందరూ కూడా కూర్చున్నారు వీలైన వాళ్ళు ప్రదక్షిణ చేసుకోండి మూడు చుట్లు మీ చుట్టూ మీద ఒక మూడు గుడి వైపు తిరగాలి हानिकानि पापान् निन्दां तरिकृतान् जातान्तान् रक्षन्त रक्षते पापो हुमा परमः पापात्मा पापं संभवः इमां कृपयादेव शरणागतोत्सदा अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष परमेश्वरी जगदीश्वरी प्रदक्षिणात्रयं समर्पयामि అందరూ కూడా నమస్కారం చేసుకోండి చేతులు జోడించి నమస్కారం చేసుకోండి చెప్పండి దేహి సౌభాగ్యం ఆరోగ్యం దేహి మే పరమం సుఖం రూపం దేహి జయం దేహి యశో దేహి విలిశో దేహి సింబల్ వేసుకొని నమస్కారం చేసుకోండి క్షమాపణాపూర్వక నమస్కారం సమర్పయామి నక్షత్ర నమస్కారం చేసుకోండి పునః పూజాగతమైన ఛత్రా సర్వోపచార పూజార్థమక్షతాం సమర్పయామి पूजा क्रियादिशोन्योनं संपूर्णदाय सज्जो वंदे नमच्छदं अंदर కూడా మంత్రహీనం క్రియాహీనం భక్తిహీనం శక్తిహీనం ద్రవ్యాహీనం శ్రద్ధాహీనం పరమేశ్వరి యత్పూజితం మయా దేవి పరిపూర్ణం తదస్సునే అనయా ఆచరిత శ్రీ దుర్గా దేవి శరత్ నవరాత్రి ఉత్సవ అంతర్గత అద్య ప్రథమ దివస కలశ స్థాపన పూర్వక స్వర్ణ కవచ అలంకృత శైలపుత్రి స్వరూపిణి ఆరాధన భగవతి సర్వాత్మిక సర్వం శ్రీ ఏతత్పదం తత్సదు జగదంబ దివ్య చరణ అరవిందార్పణం అస్తు
देवस्य देव्याः नभोस्तु देव्याः प्रसादेन च शतमानं भवति शताय पुरुषश्शतेन्द्रियायुष्येवेन्द्रिये प्रतिष्ठति स्वस्ति मन्त्रार्थः सत्या सपदा सन्तु वेदोक्तं परिपूर्णायुष्याभिर्दस्तु राजद्वारे राजमुखे सर्वदा दिग्विजये प्राप्तस्तु चंडी परांबिका दुर्गांबिका संपूर्ण ग्रह गुरुवा कटाक्ष सिद्धिरस्तु उत्सव परंपराभिवृद्धिरस्तु लोकाः समस्ताः सुखिनो भवन्तु समस्त सन्मंगलानि भवन्तु समस्त सन्मंगल तवाभिषेकं श्री जगदम्बा पादोदकं पावनं शुभम् पौत्र प्रवर्धम यस्मात् तस्मात् शुमेशाधश्रान्तिं प्रयच्छ मे धान्यं धनं पशुं बहुपुत्रलाभं शतसंवत्सरं दीर्घमायुः मदन मोहन